विश्वायुषा पुनर्नः पाहि विश्वतः सह रय्या निवर्तस्वाग्नेऽपिन्वत्स्वदारय विश्वक्ष्णया विश्वतस्परि मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मोत्सपितना श्रोत्रं विष्णुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूदरी प्रसन्ने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यकी महाधरणे महागिरिस्था शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्न्ये व्याजने सरस्दैः वायुपरिजलशयने स्वयंधारा सत्यन्दोपरि मेदिने सोपरिदत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युत वल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै धीमहि तन्नो धराः प्रचोदयात्। शृण्वन्ति श्रवणामृतस्य गोपा पुण्यामस्यापशृणोमि वाचं महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचे मेनागुं हविषा यजामः त्रेधा विष्णुर्गायो विचक्रमे महीं दिवं पृथिवी अन्तरिक्षं तच्छ्रवण इति श्रवैच्छमानाः पुण्यतुश्लोकं यजमानाय कृण्मति गृणाहि घृतवती सुमित्राधिपत्ये पयस्वतीनं दिराशानमस्तु ध्रुवादिशा विष्णुभक्तिगोरातवसोया मनोताः विष्णुम्बो दिवो जरुणपृथिव्या सूर्यामिरण्मयीं लक्ष्मीं जातवेदो ममावह यस्यां हिरण्यं विन्दे यस्यां पुरुषानहं तन्नो लक्ष्मीः प्रचोदयात्। नमः जगद्भ्यो दधाति श्रीमसानवन्तमाय ॐ अग्निमेल पुरोहितं यज्ञस्य देव भक्तजम् ॐ देत्वा वायवस्त देवावस्त विदा प्राप्य दोषेच्छतमाय कर्मणाप्याप्ताय देवभागमोज्यस्वदेवयस्वदेवयावदेनमेवायक्ष्मामावस्तेन येसदव अध्यायाय वेदये गुणानो अभिदाते यत्नो देवी।